स्वायम्भुवो मनुरथो जनसर्गशीलो दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमाभशरणं भवदं ग्रीसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभू अम्बोरुहाक्ष तव पादयुगं व्यजिन्दीत् हा हा विभो जलमहं न्यबिबं पुरस्ताद् अद्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यदोऽस्य नासापुडात् समभव शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्ताद् भूयोदकुम्भिसदृश समजृम्भधास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैर्विस्मेरदां विधिरगाद् सहसूनुभिः स्वै कोऽसावचिन्त्य महिमा किडिरुद्धितो मे नासापुडात् किमु भवेदजितस्य माया इत्थं विचिन्तयति धारति शैलमात्र सद्यो भवन् किल जगर्जित घोरघोरम् ते निनादमुपकर्ण्य जनस्तपस्ता सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तल्स्तोत्रहर्षुलमना परिणद्य भूयस्तोयाशयं विपुलमूर्तिरवादरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोल्क्षिप्तवालधिरवाङ्मुख घोरघोण तूर्णप्रदीर्णजलद परिघूर्णदक्ष्णा स्तोत्योन्मुनीन् शिशिरयन्नवतेरिधत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसादलस्तान् आगम्बयन् वसुमतीम् अगवेशयस्त्वम् दृष्ट्वा ददैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकुटिर्विभो त्वम् आपादुकान् विगणय्य सुरारिघेडान् दंष्ट्राङ्गुरेण वसुधामदधा सलीलम् अभ्युद्धरन्नधरां दशनाग्रलग्न मुस्ताङ्गुराङ्गिद इवाधिगपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्जन् क्रीडावराहवपुरीश्वर पाहि रोगात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।